यतो निदहाति वेदः स नः पश्यदति दुर्गाणि विश्वा नावेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णाम् तपसा ज्वलन्तीम् भैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीगुम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वाः पूष्य पृथ्वी बहुला न उर्वीमवातोकायतनयाय संयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावादुरिदातिवर्षि अग्ने अद्विवन्मनसा गृणानोऽस्माकम् बोध्यपिता तनूनाः कृतनाजितगुम् सहमानमुग्रमग्निगुम् भुवेम परमात् सदस्तात् स नः पश्यदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः रत्नोषिकमेभ्यो अध्वरेषु सना च होतानव्यश्च सत्सि स्वाञ्चाग्ने तनुवम् पिप्रयस्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तम् तवेन्द्र विष्णोरनुसञ्चरेम नाथस्य पृष्ठमभि संवसानो वैष्णवीम् लोक इममानयन्ता